श्रीमद्भागवतम् 9வது स्कन्दं 14வது अध्यायम्। अथ चतुर्दशोऽध्यायः। श्रीशुकोवाच अथात श्रूयतां राजन् वंशः सोमस्य पावनः यस्मिन्नैलाधयो भूपा कीर्त्यन्ते पुण्यकीर्तयः सहस्रशिरसः पुंसो नाभिहृद सरोरुहात् जातस्यासीत् सुतो धातुः अत्रि पितृसमो गुणैः तस्य दृग्भयोऽभवत् पुत्रसोमामृतमयस्किलः विप्रोषद्युडुगणानां ब्रह्मणा कल्पितः पतिः सो अयजत् राजसूयेन विजित्य भुवनत्रयं पत्नीं बृहस्पते दर्पात् तारां नाम हरद्बलात् यदा स देवगुरुणा यासितो अभीष्णसोमदात् नात्यजत् तत्कृते जज्ञे सुरदानवविग्रहः सुग्रो बृहस्पतेर्द्वेषात् अग्रहीत सासुरोडुपम् हरो गुरुसुतं स्नेहात् सर्वभूतगणावृतः सर्वदेवगणोपेतो महेन्द्रो गुरुमन्वयात् सुरासुरविनशो भूत् समरस्तारकामयः निवेदितो अताङ्गिरसा सोमं निर्भर्त्स्य विश्वकृते तारां स्वभर्त्रे प्रयाच्छ दन्तर्वतनीमवैत्पतिः त्यजासु दुष्प्रज्ञे मत्क्षेत्रादाहितं परैः नाहं त्वां भस्मसात् कुर्यां स्त्रियां सान्तान्निकस्सति तत्याज व्रीडिता तारा कुमारं कनकप्रभं स्पृहामाङ्गिरसश्चक्रे कुमारे सोम एव च ममायं न तवेद्युच्चैस्तस्मिन् विवधमानयोः पप्रच्छुर्षयो देवा नैवोचे व्रीटिता तु सा कुमारो मातरं प्राह कुपितोलिकलज्जया किं न वोचस्य सद्वृत्ते आत्मवध्यं वदासु मे ब्रह्मा ताम्रः आहूय समप्राक्षे च सान्त्वयन् सोमस्येत्याकशनकै सोमस्तं तावदग्रहीत् तस्यात्मयोनिरकृत बुध इत्यभिधां नृप बुद्ध्या गम्भीरया येन पुत्रेणापोढुरान्मुदम् ततः पुरुरवा जज्ञे इलायां य उदाहृतः तस्य रूपगुणोद्धार्या शीलद्रविणविक्रमान् श्रुत्वोर्वसीन्द्रभवेन गीयमानान् सुरर्षिणा तदन्तिकमुपयेया देवी स्मरशार्दिता मित्रावर्णयो शापाद् आभन्ना नरलोकतां निशम्य पुरुषश्रेष्ठं कन्दर्पमिव रूपिणं धृतिं विष्ठभ्य ललना उपतस्थे तदन्तिके स तां विलोक्य नृपतिर्हर्षेणोत्फुल्ललोचनः उवाच श्लक्ष्णया वाचा देवीं हृष्टतनूरुहः राजोवाच स्वागतं ते वरारोहे आश्यतां करवाम किं स्मरमस्व मया साकं रतिर्नो शाश्वतिः समाः उर्वशुवाच कस्या त्वयि न सज्जेत मनोदृष्टिश्च सुन्दर यदङ्घान्तरमासाद्य शवते हि रिरंसया एतावुरनको राजन्यासो रक्षस्व मानद संरंस्ये भवता साकं श्लाघ्य श्रीणां वरस्मृतः गृद्धं मे वीरभक्ष्यं स्यान्नेक्षे त्वान्यत्र मैथुनात्
विवाससं तत्ततेति प्रतिपेदे महामनाः अहो रूपमहो भावो नरलोकविमोहनं को न सेवेत मनुजो देवीं त्वां स्वयमागतां तया स पुरुषश्रेष्ठो रमयन्त्या यथार्हतः रेमे सुरविहारेषु कामं चैत्रराथातिषु रममानस्तया देव्या पद्मकिञ्जल्कगन्धया तन्मुखामोदमुषितो मुमुदे अहर्गणान् बहून् अपश्यन्नुर्वशीमिन्द्रो गन्धर्वान् समचोदयत् ऊर्वशीरहितं मह्यम् आस्थानं नातिशोभते ते उपेत्य महारात्रे तमसि प्रति उपस्थिते ऊर्वश्या उरणो जह्रुर्न्यस्तौ राजनिजायया निशम्या ग्रन्थितं देवी पुत्रयो नीयमानयोः हतास्म्यहं कुणोत्तेन नपुंसा वीरमाणिना यद्विश्रम्भातहं नष्टा हृतापत्या च दस्युभिः यशेते निशि संत्रस्तो यथा नारी दिवा पुमान् इति वाक्सायकैर्विद्ध प्रतोत्रैरिव कुञ्जरः निशि निस्त्रीं सा शमताय विवस्त्रोऽभ्यत्र भर्तृषा देवी सृज्योरनौ तत्र व्यद्योतन्तस्म विद्युतः आदाय मेषा वायान्तं नग्नमैक्षत सा पतिम् ऐलोपि शयने जायाम् अपश्यन् विमना इव तच्छितो विह्वलशोचन् बभ्रामोन्मत्तवन्महीं स तां वीक्ष्य कुरुक्षेत्रे सरस्वत्यां च तत्सखिः पञ्चप्रहृष्टवदना प्रागसूक्तं पुरूरवः अहो जाये तिष्ठ तिष्ठ घोरेण त्यक्तुमर्हसि मा त्वमध्याप्य निर्वृत्य वचांसि कृणवावहै सुदेहोऽयं पतत्यत्र देवि दूरं हृतस्त्वया कातान्त्येन मृका गृध्रास् त्वत्प्रसादस्य नास्पदम् ऊर्वशुवाच मामृता पुरुषोऽसि त्वं मा स्म त्वाद्युर्वृका इमे क्वापि सख्यं न वै स्त्रीणां वृकाणां हृदयं यथा स्त्रियो ह्यकरुणा क्रूरा दुर्मर्षा प्रियसाहसाः घ्नद्यल्पार्थेऽपि विश्रब्धं पतिं भ्रातरमप्युत विधायालीकविश्रम्भम् अग्नेषु त्यक्तसौहृदाः नवं नवम् अभीप्सन्त्य पुंशल्यस्वैरवृत्तयः संवत्सरान्ते हि भावेन करातृं मयेश्वरः वत्स्यत्यपत्यानि च ते भविष्यन्त्यपराणि पोः अन्तर्वत्नीम् उपालक्ष्य देवीं स प्रययो पुरम् पुनस्तत्र गतोऽब्धोऽन्ते ऊर्वशीं वीरमातरम् उपलभ्य मुदायुक्तः समुवास तया निशाम् अथैनम् ऊर्वशी प्राह कृपणं विरहातुरम् गन्धर्वाणुपधावे मां स्तुभ्यं दास्यन्ति मामिति तस्य संस्तुवतस्तुष्टा अग्निस्थालिं तदुर्नृप ऊर्वशीं मन्यमानस्तां सुबुध्यत शरण्वने स्थालिं न्यस्य वने गत्वा गृहाणाध्यायतो निशि त्रेतायां सम्प्रवृद्धायां मनसि त्रयवर्तत स्थालीस्थानं गतो अश्वत्थं समीकर्भं विलक्ष्य सः तेन द्वे अरणे कृत्वा ऊर्वशी लोककाम्यया ऊर्वशी मन्त्रतो ध्यायन् नधरारणिमुत्तराम् आत्मानम् उभयोर्मे मध्ये यत्तत् प्रजननं प्रभुः
तस्य निर्मन्थनाज्जातो जातवेदविभावसुः प्रयासविद्यया राज्ञा पुत्रत्वे कल्पितस्त्रिवृत् तेनायजत यज्ञेशं भगवन्तम् अधोक्षजम् उर्वशीलोकमन्विचन् सर्वदेवमयं हरिम् एक एव पुरा वेद प्रणव सर्ववाङ्मयः देवो नारायणो नान्य एकोऽग्निर्वर्ण एव च पुरुरवस एवासीत् त्रयीत्रेतां मुखे नृप अग्निना प्रजया राजा लोकं गान्धर्वमेयिवान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे ऐलोपाख्याने चतुर्दशोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।